ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ओम शांति शांति शांति। श्री गुरुभ्यो नमः। हरि ओम। धन्यवादः भगिनि। अस्तु, गतसप्ताहे अहं विषयद्वयस्य विषये दोषः कृतः। इत्युक्ते अत्र चुरादिगणे केवलं चुरादिगणे अकारान्तदातवः भवति, अन्येषु गणेषु न भवति। अत्र स्मरन्तु सर्वे, चुरादिगणे एव केवलम् अकारान्तदातवः सन्ति, अन्येषु गणेषु नास्ति। द्वितीयः विषयः, अत्र केवलं चुरादिगणे अकारवर्णः उपधावर्णः भवति चेत् तत् केवलं चुरादिगणे वृद्धिकार्यं भवति। अतः एव तड्, ताड्, शल्, क्षाल् इति भवति। अन्येषु गणेषु उपधावर्णः अकारः सन्ति एव, किन्तु तत्र किमपि कार्यं न भवति। केवलं चुरादिगणे उपधावर्णः अकारः अस्ति चेत् तत्र वृद्धिकार्यं भवति। गतसप्ताहे तस्मिन् विषये किञ्चित् क्लेशः आसीत्, भ्रमः आसीत्, अतः अहं दोषं कृतवती। इदानीं स्पष्टं करोमि। अतः स्मरन्तु, चुरादिगणे उपधावर्णः अकारः अस्ति चेत् तस्य वृद्धिकार्यं भवति। केवलं चुरादिगणे अकारान्तदातवः सन्ति। अतः अकारोपदः अकारान्तः तत्र भेदः अस्ति। अकारान्तदातवः इत्युक्ते अजन्तदातवः। अतः अकारान्तदातवः केवलं चुरादिगणे सन्ति, अन्येषु गणेषु नास्ति। एतदेव अहं स्पष्टं कर्तुम् इष्टवती। किमपि संशयः अस्ति वा? किमपि संशयः अस्ति चेत् पृच्छन्तु। रुकु महोदये, भवती कैटरेक्ट सर्जरी आसीत् किल, न कृतवती वा? Yeah. Cataract. Yes, I have done. I'm did? feeling better. Yeah, Mangalavare. Oh. This was सङ्गणकं भवती पश्यति सम्यक् वा? किमपि? No, for Kangana, I need glasses. Yeah, but this was easy. The previous one was difficult, but this was not bad at all. Thank God. Oh, too much Bagni. Astu. But I don't want to miss the class, because if I miss it, then it's very difficult to catch up. अस्तु, किमपि संशयः अस्ति वा? महोदय, संशयः नास्ति, अवगतम् अस्ति अपि, परन्तु स्मरणविषये I guess more पुनः कृत्वा आगच्छति भगिनी, चिन्ता मास्तु। एकवारं द्विवारम् अत्र धातु कस्मिन् गणे अस्ति इति दृष्ट्वा परिचयः भवति, अतः चिन्ता मास्तु। इदानीं सर्वे जानीमः, तत्र बादिगणे इत्युक्ते तत्र गुणकार्यं भवति, चुरादिगणे गुणकार्यं भवति किल। तादृशं धातुविषये अपि कीदृशः धातुः कुत्र अस्ति अत्र ऊहं कर्तुं शक्नुमः। अत्र लट् रूपं किम् इति दृष्ट्वा वयम् इदानीम् ऊहं कर्तुं शक्नुमः, वादिगणे कथं भवति, तुदादिगणे कथं भवति इति। अतः चिन्ता मास्तु, अभ्यासं कृत्वा आगच्छति।
अहं अहम् एवं लेखितुं शक्नोमि, परन्तु नियमाः बहु कठिना एव। तादृशं नास्ति भगिनि, पुनः पुनः अभ्यासं कृत्वा आगच्छति। धन्यवादः महोदय, वेरि पेशेंट्। आदौ वयं किमपि क्रियापदानि न ज्ञातवन्तः एव। यदा वयं प्रथमस्तरे आसीत्, प्रवेश परिचय किमपि तत्र पठति नयति, वयं सर्वे ज्ञातवन्तः। पठति इत्युक्ते टु रीड्, नयति इत्युक्ते टु क्यारी इति। तादृशं धातुपरिचयः अपि भवति, तदनन्तरं गणस्य परिचयः अपि भवति, अतः चिन्ता मास्तु। भगिनी, पा धातु कथं पिबति इति रूपं प्राप्नोति, किञ्चित् वक्तुं शक्यते वा? अस्तु। भ्वादिगणे अस्ति, तत्र किमपि गुणकार्यं वा कथं तद् भवति इति? अहम् उक्तवती तत्र भ्वादिगणे आकारान्त धातुः तत्र विशिष्टकार्यं भवति। आकारान्त धातौ, केवलम् आकारान्त धातौ विशिष्टकार्यं भवति। किं विशिष्टकार्यम् आकारान्त धातौ इत्युक्ते तत्र पास्थाने पिब इति आदेशः भवति। अत्र अहं एकवारं दर्शयामि, सूत्रमपि अहं दर्शितवती। Yeah, we saw it 2 weeks before. Yeah. अत्र पा धातु पश्यामः चेत् पिबति इति अस्ति। अत्र किं सूत्रमस्ति, तत्र सूत्रे किं वदति, अत्र पा धातुः अस्ति चेत् तस्मिन् स्थाने पिबति, पिब इति आदेशः भवति। अत्र सोपानानि सन्ति, तत्र पश्यतु। अत्र पा इति धातुः अस्ति, तत्र एतस्य सूत्रस्य कारणेन पा स्थाने पिब इति आदेशः भवति। तदनन्तरम् अतो गुणे इत्यनेन अत्र अकारस्य लोपः भवति, केवलं पिब् इति एव अवशिष्यते। तदनन्तरं शक् तिङ् प्रत्यय योजयित्वा पिबति इति भवति। अतः एतस्मिन् सूत्रे किं वदति, पास्थाने पिब आदेशः भवति, ग्रास्थाने जिग्र आदेशः भवति, धमास्थाने धमति दम आदेशः भवति, तास्थाने तिष्ठ, तादृशम्। इदानीं स्मृतवती। अतः पास्थाने धात्वादेशः तत्र भवति, केवलं वादिगणे तादृशं भवति आकारान्तधातौ। अस्तु, इदानीम् अद्य वयं पश्यामः। अत्र स्वादिगणस्य विषये अहं किञ्चित् लट्लकाररूपाणि विषये वक्तुम् इच्छामि। स्मरन्ति वा, स्वादिगणे नु, एकनिमिषम्, एक्सेल् शीट् एव आदौ दर्शयामि, तदनन्तरं स्लैड्। अत्र स्वादिगणे हलन्तधातौ अत्र यदा परस्मैपदी रूपं भवति, शक् इति धातुः परस्मैपदी रूपं, परस्मैपदी धातुः। अत्र तत्र नु इति वस्तुतः स्वादिगणस्य विकरणप्रत्ययः नु, किन्तु नु नो इति भवति, विकरणप्रत्ययस्य गुणः भवति। कुत्र भवति विकरणप्रत्ययस्य गुणः, केवलं परस्मैपदी धातौ भवति। परस्मैपदी धातुषु एव विकरणप्रत्ययस्य गुणकार्यं भवति। अतः शक् इति धातुः परस्मैपदी धातुः, तत्र नु नो इति विकरणप्रत्ययस्य गुणकार्यं भूत्वा नु नो इति भवति। किन्तु आत्मनेपदी धातुः अस्ति चेत् तत्र विकरणप्रत्ययस्य गुणः न भवति, अतः नु नु इत्येव तिष्ठति। अतः अश् इति धातुः
तत्र नु इति विकरणप्रत्यय योजयित्वा ते इति आत्मनेपद तिङ् प्रत्ययः योजयित्वा अश्नुते इति अस्ति। तादृश धातुः केवलं द्वयमेव अस्ति। स्वादिगणे केवलं धातुद्वयमेव अस्ति। अश् इति धातुः एकः आत्मनेपदी धातुः, स्तिग् इति धातुः एकः आत्मनेपदी धातुः। तेषु केवलं तयोः केवलं किं भवति, केवलं नु इत्येव योजनीयं। तत्र गुणकार्यं विकरणप्रत्ययस्य गुणकार्यं न भवति। इदानीं वयं शक् इति धातु तस्य लट् लकार रूपाणि पश्यामः। अत्रापि पश्यतु, प्रथमकालं तत्र पश्यतु, तत्र नो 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 इति अस्ति। नुकारः नु इति नो इति भवति। किन्तु प्रथमपुरुष द्विवचने बहुवचने, मध्यमपुरुष द्विवचने बहुवचने, उत्तमपुरुष द्विवचने बहुवचने तत्र नु इति एव अस्ति। अतः इदानीं वयं किं स्मर्तव्यं, तत्र गुणकार्यं केवलं प्रथमपुरुष एकवचने, उत्तमपुरुष एकवचने, मध्यमपुरुष एकवचने, उत्तमपुरुष एकवचने एव भवति। किमर्थं चेत् अत्र तिङ् प्रत्ययः नवतिङ् प्रत्ययाः सन्ति किल। ति तः अन्ति, सि तः त, मी वः मः। तत्र केवलं ति सि मि एकवचन प्रत्ययाः ते एव गुणकार्यस्य सहायं करोति। अन्य प्रत्ययाः ते न कुर्वन्ति। अतः एव तत्र सर्वत्र नु इति एव सन्ति। अतः द्विवचने बहुवचने तस्य तिङ् प्रत्ययः गुणकार्यस्य बाधनं करोति। It affects the gunakarya. So that is why in ekavachane eva tatra no iti asti. Shaknoti, shaknoshi, shaknomi iti. द्विवचने बहुवचने विकरणप्रत्ययस्य गुणकार्यं न भवति। महोदय, स्वादिगणे एव तद् भवति और अन्यत्र गणे उ इति अन्येषु गणेषु तनादिगणे अपि भवति। अग्रिम स्लैड् मध्ये अस्ति। अस्तु अस्तु। आदौ स्वादिगणे वयं पश्यामः, तदनन्तरं तनादिगणे अपि पश्यामः। अस्तु महोदय। सो अत्र पश्यन्तु, अत्र शक्, आप्, साद् त्रयः अपि हलन्त धातवः। तत्र सर्वत्र तादृशमेव गतिः। तत्र केवलम् एकवचने एव विकरणप्रत्ययस्य गुणकार्यं भवति। द्विवचने बहुवचने विकरणप्रत्ययस्य गुणकार्यं न भवति। यथा आत्मनेपदी रूपे तादृशं तत्रापि द्विवचने बहुवचने विकरणप्रत्ययस्य गुणकार्यं न भवति। अतः एव नु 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 इति अस्ति सर्वत्र। किन्तु अजन्तधातौ पश्यतु, तत्र उत्तमपुरुष द्विवचने बहुवचने रूपद्वयं स्तः, रूपद्वयमस्ति। चिनुवः यथा शक्नुवः तादृशं चिनुवः, चिन्वः इति अपि अस्ति। तादृशं बहुवचने यथा शक् धातौ शक्नुमः इति अस्ति, तादृशं चिनुमः इति अस्ति। किन्तु अन्य अपि रूपम् अस्ति, चिन्मः इति अस्ति। तत्र किमर्थं रूपद्वयमस्ति? हलन्तधातौ तादृशं नास्ति। अजन्तधातौ रूपद्वयमस्ति। किमर्थं? तत्र पश्यतु, तत्र एकं सूत्रम् अस्ति। तत्र सूत्रस्य संख्या अत्र अस्ति। वयं तत्र पश्यतु, आदौ हलन्तधातौ शक्नुवः तत्र किम् अस्ति? के वर्णाः सन्ति? शकारः, अकारः, ककारः, नकारः, उकारः, वकारः, अकारः। अत्र उ इत्येव विकरणप्रत्ययः। उ इत्येव अत्र नु इति विकरणप्रत्ययः। किन्तु तत्र उकारात् पूर्वं
ऊकारात् पूर्वं संयोगवर्णः अस्ति चेत् तत्र उकारस्य लोपः न भवति। संयोगः इत्युक्ते किम्? संयोगः इत्युक्ते संयोगवर्णः इत्युक्ते किम्? Similar or two consonants. Two consonants put together, संयोगः. Okay. संयोगः इत्युक्ते the two consonants together. क्ष, इक्, ककारः, शकारः, अकारः इति अस्ति किल? It has a name, another name for that. Kopi smaranti va? When we have two consonants together, tasya nama asti kila? Samyuktaksharam. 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 So that samyuktaksharam ityukte kim? Sanyogah. Atra two consonants are there. Kakarah asti, nakarah asti. Ukarat purvam. उकारः उकारात् पूर्वं संयोगः वर्णः सन्ति। अतः तत्र उकारस्य लोपः न भवति। अतः एव आप्नुवः, शक्नुवः, शक्नुमः, आप्नुवः, आप्नुमः, साध्नुवः, साध्नुमः तत्र उकारः श्रूयते। किन्तु अजन्तधातौ अत्र पश्यतु, चिनुवः चकारः अस्ति, इकारः अस्ति, नकारः अस्ति, उकारः अस्ति, वकारः अस्ति, तदनन्तरम् अकारः विसर्गः। तत्र उकारात् पूर्वं पश्यतु, संयोगवर्णः नास्ति। नकारः अस्ति, किन्तु तस्मात् पूर्वं स्वरः एव अस्ति। एकः स्वरवर्णः अस्ति, एकः व्यञ्जनमस्ति। व्यञ्जनद्वयम् इति नास्ति तत्र। अतः तत्र उकारस्य लोपः विकल्पेन भवति। एतत् सूत्रं, तत्र एकं सूत्रम् अस्ति, तस्मिन् सूत्रे किं वदति? यदा संयोगवर्णः उकारात् पूर्वं भवति तत्र उकारस्य लोपः न भवति इति। संयोगवर्णः नास्ति चेत् तत्र उकारस्य लोपः भवति, किन्तु विकल्पेन भवति। अत्र पश्यतु, एतत् सूत्रं लोपश्चास्यान्यतरस्यां मोहो। लोपश्चास्यायन् अत्र अन्यतरस्याम्, अन्यतरस्याम् इत्युक्ते अन्तर्भूतः, वित् इन् द वर्ड् तादृशम्। यदि प्रत्ययस्य अन्ततः उकारः असंयोगपूर्वः अस्ति तर्हि तस्य मकारे वकारे च परे विकल्पेन लोपः भवति। अत्र नियमद्वयमस्ति। उकारात् पूर्वं संयोगवर्णः अस्ति वा, उकारात् परः, उकारात् अनन्तरं मकारः नो चेत् वकारः अस्ति वा, द्वयमपि द्रष्टव्यम्। अत्र वकारः मकारः अनन्तरम् अस्ति चेदेव अत्र संयोगवर्णः अस्ति वा, संयोगवर्णः नास्ति वा इति द्रष्टव्यम्। अतः प्रथमः नियमः वकारः मकारः अस्ति वा उकारात् अनन्तरम् इति द्रष्टव्यम्। तदनन्तरम् उकारात् पूर्वं संयोगवर्णः अस्ति वा, संयोगवर्णः अस्ति चेत् उकारस्य लोपः भवति। अतः एकमेव रूपं भवति, उकारस्य लोपः न भवति, क्षम्यताम्, एकमेव रूपं भवति। अतः आप्नुवः, शक्नुवः, साध्नुवः, तादृशं बहुवचने अपि शक्नुमः, आप्नुमः, साध्नुमः इति। किन्तु अजन्तधातौ अत्र संयोगवर्णः नास्ति इति कारणेन उकारस्य लोपः विकल्पेन भवति। अतः एव रूपद्वयम्। उकारस्य लोपः न भवति चेत् चिनुवः, उकारस्य लोपः भवति चेत् चिन्वः। तादृशं चिनुमः उकारस्य लोपः न भवति, उकारस्य लोपः भवति चेत् चिन्मः।
महोदय पुनरेकवारं कृपया सूत्रं दर्शयितुं शक्नोति वा? एतदेव सूत्रं 64107 एतदेव सूत्रम्। धन्यवादः महोदय। सो एतस्मिन् सूत्रम् आश्रित्य एव तत्र एतादृशं रूपाणि सिद्ध्यति। अतः हलन्तधातौ एकमेव रूपं भवति, तत्र उकारस्य लोपः न भवति। अजन्तधातौ रूपद्वयं भवति, उकारस्य लोपः विकल्पेन भवति। अतः एव अत्र ची धातौ चिनुवः अपि अस्ति, चिन्वः अपि अस्ति। केवलम् उत्तमपुरुषद्विवचने बहुवचने तादृशं भवति। किमर्थं चेत् अत्र नियमः अस्ति, उकारात् अनन्तरं वकारः अस्ति चेत्, मकारः अस्ति चेत् तदनन्तरं वयम् अत्र संयोगवर्णः अस्ति वा उकारात् पूर्वम्। अतः अत्र कार्यम् उकारात् अनन्तरं किम् अस्ति इति दृष्ट्वा उकारात् पूर्वं भवति। संयोगः वर्णः अस्ति चेत् उकारस्य लोपः न भवति। संयोगवर्णः अस्ति, संयोगवर्णः नास्ति चेत् उकारस्य लोपः विकल्पेन भवति। स्पष्टं वा? एकवारम् एतत् पश्यतु, किमपि संशयः अस्ति चेत् पृच्छन्तु। सूत्रस्य कारणेन परिमाणं न भवति, परिमाणम् अस्ति, तत्र सूत्रः कृतः। किं किं किम् उक्तवती? संस्कृतभाषा was the first development. So सूत्रस्य कारणेन परिमाणं न भवति, परिमाणम् अस्ति, ततः सूत्रः कृतः। अतः अस्माभिः अवगन्तव्यं किम् इत्युक्ते तत्र कस्मिंश्चित् प्रदेशे कस्मिंश्चित् प्रदेशे चिनुवः इति आसीत्, कस्मिंश्चित् प्रदेशे चिन्वः इति प्रयोगः आसीत् इति। केचन जनाः चिनुवः, केचन जनाः चिन्वः। तत् सूत्रं सर्वेषु गणेषु अपि सर्वेषु गणेषु कथं भवति? अत्र उकारः कुत्र श्रूयते? अन्ते केवलं स्वादि, स्वादि तनादि, स्वादिगणे तनादिगणे उकारः अन्ते श्रूयते। विकरणप्रत्ययः श्नु इति विकरणप्रत्ययः स्वादिगणे, उ इति विकरणप्रत्ययः तनादिगणे। अतः अत्र अन्ये उदाहरणानि, यथा ची धातुः तादृशम् अन्ये अजन्तधातुषु अपि तादृशमेव भवति। रूपद्वयं भवति, उत्तमपुरुषद्विवचने, उत्तमपुरुष बहुवचने। स्पष्टं वा? इदानीं तनादिगणे किं भवति? तनादिगणे अजन्तधातुः केवलम् एकः एव धातुः अस्ति, कृ धातुः एव। तनादिगणे 10 धातवः एव सन्ति, एकः धातुः अजन्तधातुः, 9 धातवः हलन्तधातवः। अत्र तनादिगणे हलन्तधातौ अत्र पश्यन्तु, वयं किं दृष्टवन्तः? हलन्तधातौ एकमेव रूपं भवति इति स्वादिगणे दृष्टवन्तः, किन्तु तनादिगणे हलन्तधातौ रूपद्वयं भवति। यथा स्वादिगणे अजन्तधातौ रूपद्वयं भवति, तादृशं तनादिगणे हलन्तधातौ रूपद्वयं भवति।
किमर्थम् इत्युक्ते सेम् रूल् तत्र उकारात् परं वकारः मकारः अस्ति वा इति आदौ पश्यन्तु तदनन्तरम् उकारात् पूर्वं संयोगवर्णः अस्ति वा इति पश्यतु तत्र संयोगवर्णः नास्ति अतः एव तत्र रूपद्वयं भवति अत्र स्वादिगणे विकारणप्रत्यये एव नकारः आसीत् श्नु इति किन्तु तनादिगणे धातौ एव नकारः भवति विकरणप्रत्यये न विकरणप्रत्ययः केवलम् उकारः एव अतः एव तत्र संयोगवर्णस्य अवकाशः एव नास्ति भेदः अवगच्छति वा अस्तु महोदय अत्र स्वादिगणे विकरणप्रत्यये नु अस्ति श्नु इति नु अस्ति तत्र किन्तु तनादिगणे विकरणप्रत्ययः केवलम् उकारः एव धातौ एव नकारः अस्ति अन्ते अतः एव तत्र संयोगवर्णस्य अवकाशः एव नास्ति अतः यथा स्वादिगणे अजन्तधातौ रूपद्वयं भवति तादृशं तनादिगणे हलन्तधातौ रूपद्वयं भवति अत्र तनुवः तन्वः तनुमः तन्मः तादृशं सन् इति धातुः अस्ति चेत् सनुवः सन्वः सनुमः सन्मः एतादृशं भवति एकवारं द्विवारं दृष्ट्वा स्मरन्ति चिन्ता मास्तु सर्वे ज्ञातुं शक्नुमः नवधातवः सर्वे नुकाराः सेम् रूल् यदा नवधातवः सर्वे नकारान्तधातवः नवधातवः आम् किन्तु तत्र एकः धातुः आत्मनेपदी धातुः ओके ओके एकवारं सो सर्वत्र तादृशमेव भवति तनादिगणे नवधातौ किन्तु नवधातुषु एकः धातुः तत्र आत्मनेपदी धातुः सो अत्र पश्यन्ति चेत् तन् सन् तत्र क्षन् तत्रपि तादृशमेव क्षणुवः क्षण्वः क्षणुमः क्षण्मः एतादृशमेव सर्वेषु धातुषु भवति अत्र क्षिणुवः क्षिण्वः क्षिणुमः क्षिण्मः एतादृशमेव सर्वेषु धातुषु एतादृशमेव ऋणुवः तादृशम् सो सर्वेषु धातुषु तादृशमेव भवति तृणुवः तृण्वः एतादृशम् केवलं तत्र मन् धातुः आत्मनेपदी धातुः अतः वन् अपि आत्मनेपदी मन् अपि आत्मनेपदी धातुः अत्रापि रूपद्वयं भवति अत्र उभयपदी धातुः किमर्थम् अत्र आत्मनेपदी इति अस्ति किन्तु रूप अस्तु अत्र आत्मनेपदी इत्येव अस्ति किन्तु एक्स्क्लमेटरी मार्क् अपि अस्ति तत्र अस्तु अहम् एकवारं किम् इति उभयपदी इति तत्र किन्तु वन् इति उभयपदी तत्र आत्मनेपदी एव तत्र आत्मनेपदी इत्येव अस्ति तत्रापि आत्मनेपदी इत्येव अस्ति अतः मन् इति धातुः किमपि अत्र रूपं किञ्चित् भिन्नः भवति तत्र आत्मनेपदी रूपाणि किञ्चित् भिन्नः भवति किन्तु तत्र मनुते एकवचनरूपं तत्र गुणकार्यं न भवति आत्मनेपदी सर्वेषु धातुषु गुणकार्यं न भवति एव सर्वेषु धातुषु गुणकार्यं न भवति विकरणप्रत्ययस्य तत्र अन्यत् सूत्रस्य कारणेन तत्र मन्वाते इति भवति किञ्चित् भिन्नानि सोपानानि तत्र सन्ति सन्धिः भवति महोदय तत्र न उ प्लस् सन्धिः यण् सन्धि सन्धिकार्यमपि भवति सन्धिकार्यं
सन्धिकार्यमपि भवति। तत्र पश्यतु, तत्र उकारस्य स्थाने इको यनचि इत्यनेन यन् सन्धिकार्यं भवति। तदनन्तरं मन्वाते अत्र आताम् इत्येव आत्मनेपदी लट्लकार द्विवचनस्य प्रत्ययः, अतः मन् आताम् इति भवति। तदनन्तरं विकरणप्रत्यय उ मध्ये आगच्छति। तदनन्तरम् आतां स्थाने आते इति भवति। तदनन्तरम् उकारस्य स्थाने वकारः यन् सन्धिकारणेन आगच्छति, मन्वाते इति अस्ति। इदानीं वयं परस्मैपदी धातुरूपं सम्यक् जानीमः। आत्मनेपदीरूपं केवलं लट् एकवचने, प्रथमपुरुष एकवचने रूपं, तत्र किमपि विशिष्टकार्यमिति किमपि नास्ति। केवलं विकरणप्रत्ययः योजनीयं, तदनन्तरम् आत्मनेपदी तिङ् प्रत्ययः योजनीयं, ते तावदेव। तत्र गुणकार्यं न भवति इति स्मरन्तु। आत्मनेपदी रूपेषु अपि गुणकार्यं न भवति। किमपि संशयः अस्ति वा? न संशयः, अवगतम्। सो इदानीं वयं ज्ञातुं शक्नुमः किल किमर्थं तत्र रूपद्वयं भवति इति। अस्तु, तत्र इदानीं परिमाणं विकल्पेन अस्ति, ततः एव रूपद्वयम् अस्ति। आम् आम्, सत्यं, विकल्पेन एव भवति। उकारस्य लोपः इति कर्तव्यम् इति न। कर्तुम् इच्छति चेत् कुर्वन्तु, नो चेत् मास्तु, न आवश्यकम्। अस्तु, इदानीं रुदादिगणविषये पश्यामः। तत्र रुदादिगण तस्मात् पूर्वं किञ्चित् आगमः विषये, वर्णस्य आगमः विषये पश्यामः। आगमः त्रिविधा सन्ति। तित्, कित्, मित् इति आगमः, वर्णस्य आगमः त्रिविधः सन्ति। अत्र टित् इत्युक्ते किम् इति अग्रिम स्लैड् मध्ये अस्ति। कित् इत्युक्ते किम्, मित् इत्युक्ते किम् इति। किन्तु टित् इत्युक्ते आगमः आदौ भवति इति अर्थः। कस्य आदौ भवति? धातोः आदौ भवति, नो चेत् प्रत्ययस्य आदौ अपि भवति। कित् इत्युक्ते धातोः अन्ते भवति, नो चेत् आगमः प्रत्ययस्य अन्ते भवति इति अर्थः। मित् इत्युक्ते वस्तुतः मध्ये इति न वक्तुं शक्नुमः, मध्ये भवति, किन्तु तत्र अन्तिम अच् वर्णात् परः, अन्तिम अच् वर्णात् अनन्तरम् एव आगमः भवति। धातुषु मध्ये अकारस्य आगमः भवति इति चेत् तत्र अकारस्य आगमः मध्ये इति वस्तुतः मध्ये भवति इति न वक्तुं शक्नुमः। तत्र अन्तिमस्वरस्य अनन्तरम्, अन्तिमस्वरात् अनन्तरम् एव भवति आगमः मित् अस्ति चेत्। अतः प्रत्यये अपि तादृशमेव आदौ भवति। प्रत्यय आगमः, किमपि वर्णस्य आगमः भवति चेत् आदौ भवति, अन्ते भवति, नो चेत् मध्ये अन्तिमस्वरस्य अनन्तरं भवति, अन्तिमस्वरात् अनन्तरं भवति। अत्र एकं सूत्रम् अस्ति, आद्यन्तौ टकितौ इति। द्विवचने अस्ति, आदिः अन्तः मिलित्वा आद्यन्तौ। तादृशं तत्र टक् इतौ, टित् कित्। पूर्व स्लैड् मध्ये वयं दृष्टवन्तः टित् कित् इति, तथैव तत्र टकितौ, टकारः इतौ, टकारः ककारः इतौ इति अर्थः।
इत्युक्ते टित् कित् इति अर्थः। टित् कितौ यस्य उक्तौ तस्य क्रमात् आद्यन्तावयवौ स्तः इत्युक्ते टित् आदि अवयवः, अवयवः इत्युक्ते पार्ट, द फर्स्ट पार्ट इन द फर्स्ट where it will come, the आगमः टित् आगमः केवलम् आदौ भवति, धातोः आदौ भवति, नो चेत् प्रत्ययस्य आदौ भवति। कित् इत्युक्ते अन्ते भवति, वर्णस्य आगमः धातोः अन्ते भवति, नो चेत् प्रत्ययस्य अन्ते भवति इति अर्थः। अतः एव आद्यन्तौ टकितौ, आदिः इत्युक्ते टित्, अन्तः इत्युक्ते कित्। टित् आगमः तत्र एतादृशमेव भवति, अट् इट् नुट् इति। अट् इत्युक्ते किम्? अत्र एकम् उदाहरणं पश्यामः। सूत्रे एव वदति आगमः कुत्र भवति इति, सूत्रे एव भवति। उदाहरणार्थम् एकं सूत्रं स्वीकुर्मः। लुङ् लङ् लृङ् श्वडुदातः इत्युक्ते लुङ् लङ् लृङ्क्षु अट् उदातः इति अर्थः। अत्र केवलं लङ् स्वीकुर्मः। लङ् लकारे किं भवति? धातोः पूर्वम् अट् आगमः भवति। अट् इत्युक्ते किं? तत्र अट् इत्युक्ते अकारस्य आगमः भवति। तकारः अस्ति इत्युक्ते किं? तत्र अकारस्य आगमः आदौ एव भवति इति अर्थः। अतः टित् कित् इत्युक्ते अनुबन्धाः इति उच्यन्ते। टित् कित् मित् अनुबन्धाः इत्युक्ते मार्कर्स्, इट् मार्क् द पोसिशन् आफ् द कमिङ्ग् लेटर्। आगमवर्णः कुत्र भवति, आदौ भवति वा अन्ते भवति वा कुत्र भवति इति इट् विल् स्पेसिफै। सः अनुबन्धः एव सूचयति। सो अत्र अट् इति अस्ति चेत् अकारस्य आगमः भवति, अन्ते टकारः अस्ति, अतः यु हेव् टु अण्डर्स्टाण्ड् अकारस्य आगमः केवलम् आदौ भवति इति। अत्र लङ् लकारे किं भवति? पठत्, पट् इति धातुः, तत्र पठत् पूर्वमेव अकारः योजनीयम्, अतः एव अट्। लुङ् लङ् लृङ्क्षु अट् उदातः, उदातः इत्युक्ते पूर्वं भवति तादृशम् अर्थः। अतः एव लङ् लकारे अकारस्य आगमः आदौ भवति। सूत्रे अस्ति लुङ् लङ् लृङ्क्षु अट् उदातः इति। अतः वयम् अवगन्तुं शक्नुमः तत्र अकारस्य आगमः भवति, अत्र टकारः अन्ते अस्ति इति कारणेन आदौ एव अकारस्य आगमः भवति इति। तादृशमेव लिखत्, तत्र अकारः आदौ भवति, अकारस्य आगमः आदौ भवति, अतः एव अलिखत् इति। इट् आगमः इत्युक्ते वयं सर्वे जानीमः इडागमः। इडागमः सर्वदा प्रत्ययात् पूर्वमेव भवति, प्रत्ययस्य आदौ एव इडागमः सर्वदा भवति, धातोः पूर्वं न, प्रत्ययात् पूर्वम् एव। तत्र पट् इति धातुः, प्रत्ययः तुमुन् प्रत्ययः तुम् इति अस्ति, तस्मात् पूर्वमेव इकारस्य आगमः भवति, अतः एव इट्। इट् इत्युक्ते इकारस्य आगमः कुत्र भवति? अत्र टकारः अस्ति, अतः आदौ एव भवति। कस्य आदौ इत्युक्ते तत्र किमपि अन्यत् सूत्रम् अस्ति, तत् अहं न दर्शितवती, अहं केवलं लङ् एव स्वीकृतवती, एकं सूत्रमेव स्वीकृतवती, किन्तु तत्रापि किमपि सूत्रम् अस्ति, तत् सूत्रम् आश्रित्य किं भवति, तस्मिन् सूत्रे एव भवति इडागमः आदौ भवति, प्रत्ययात् पूर्वं भवति इति। अतः एव इडागमः सर्वदा प्रत्ययात् पूर्वमेव भवति। बिफोर द pratyaya only idagamaha always happens.
अतः तुमुन् प्रत्ययः स्वीकुर्मः चेत् तुम् इति तुमुन् प्रत्ययः तस्मात् पूर्वमेव इ भवति पठितुम् इति। तादृशमेव तव्यतपि तव्य प्रत्ययः पूर्वमेव इकारस्य आगमः भवति, अतः एव पठितव्यम् इति भवति। सो इडागमः वयं सामान्यतः वयं जानीमः तवस्तु रूपे भवति, स्थ तत्र भवति, तदनन्तरं त्वा, तुमुन्, तव्यत्, पञ्चस्थलेषु इडागमः भवति एव प्रत्ययात् पूर्वं। पठितुं, पठित्वा, पठितव्यं, पठितवान्, पठितः, सर्वत्र इकारस्य आगमः प्रत्ययात् पूर्वं भवति। तादृशं नुट् किमपि संशयः अस्ति वा? Can we assume that all kridantas have the idagamaha pratyayat purvam? Not all the kridantas have the idagamaha. केचन कृदन्तेषु एव भवति चेत् प्रत्ययात् पूर्वमेव भवति. Okay, so that there must be a sutram to designate what kridantaha have that as the, okay. Afterwards I'll add it to the slide, maybe the sutram, if you want to know. I can अनन्तरम् अहं योजयामि. किन्तु इडागमः इत्युक्ते सर्वदा प्रत्ययात् पूर्वमेव भवति, अतः एव इट् इति इकारवर्णस्य आगमः सूचयति, टकारः प्रत्ययात् पूर्वम् आदौ एव भवति इति सूचयति। अत्र लङ् लकारे धातोः पूर्वं भवति अकारस्य आगमः, अत्र इट् इडागमः प्रत्ययात् पूर्वं भवति, अतः आगमः धातोः पूर्वमपि भवति प्रत्ययात् पूर्वमपि भवति। तादृशं नुट् इति अस्ति, तत् नकारः एव आगमः, उकारः केवलम् उच्चारणार्थम् अस्ति, तत्र किमपि कार्यं किमपि नास्ति, केवलम् उच्चारणार्थम् अस्ति, अतः नकारः एव आगमः, उकारः केवलम् उच्चारणार्थं। टकारः किं सूचयति? आदौ भवति इति। अत्र पश्यतु, विभक्तिरूपाणि सन्ति, षष्ठी विभक्ति, सर्वत्र षष्ठी विभक्ति बहुवचनं नाम नाम इति भवति, रामानां, लतानां, तादृशं सर्वेषु धातुषु षष्ठी विभक्ति बहुवचनं नाम नाम इति श्रूयते। भवताम् इति तत्र अन्यत्, तत्र वयं न गच्छामः, सामान्यतया 90% विभक्तिरूपाणि, षष्ठी विभक्तिरूपाणि नाम नाम इत्येव श्रूयते। अत्र नकारस्य आगमः भवति, अत्र सुप्रत्ययात् पूर्वं, षष्ठी विभक्ति बहुवचनं सुप्रत्ययः आम्, तस्मात् पूर्वं नकारस्य आगमः भवति, तत्रापि प्रत्ययात् पूर्वमेव भवति। विभक्तिरूपाणि अपि षष्ठी विभक्ति बहुवचने सुप्रत्ययात् पूर्वं नकारस्य आगमः भवति, अतः एव नदीनां, रामानां, रमानां सर्वम्। किमपि संशयः अस्ति वा? अस्तु, अतः इदानीं वयं दृष्टवन्तः टित् विषये। सो टित् इत्युक्ते तत्र टकारः भवति अन्ते, तदेव टित्। टित् इत्युक्ते टकारः अन्ते भवति, आगमः वर्णः कः, तदनन्तरम् अन्ते टकारः अस्ति चेत् वयम् अवगन्तुं शक्नुमः आदौ भवति इति। कित् आगमः अन्ते भवति। उदाहरणार्थं पुक् स्वीकुर्मः, तत्रापि पकारस्य आगमः भवति, उकारः केवलम् उच्चारणार्थं,
ककारः सूचयति अन्ते भवति इति। ककारस्य आगमः अन्ते भवति, धातोः अन्ते भवति पुक् आगमः। अत्र निजन्तरूपं वयं जानीमः। तत्र आकारान्त धातौ सर्वेषु केवलं पा धातु त्यक्त्वा अन्येषु आकारान्त धातुषु पकारस्य आगमः भवति। दा धातु दापयति, न्या धातु ज्ञापयति। तादृशं तत्र किं भवति, निजन्तधातौ दा इति धातुः तत्र पकारस्य आगमः भवति अन्ते, धातोः अन्ते भवति। तदनन्तरम् एव वयं निच् प्रत्ययः योजनीयम्। सो तत्र धातोः अन्ते भवति। अतः निजन्तरूपे, निजन्तधातुरूपे धातोः अन्ते पकारस्य आगमः भवति। पुक् इति अस्ति तत्र। पुक् इति अस्ति चेत् तत्र पकारस्य आगमः भवति। उकारः केवलम् उच्चारणार्थं, ककारः अस्ति इत्यनेन वयं ज्ञातुं शक्नुमः अन्ते एव भवति इति। तत्र धातोः अन्ते भवति। अतः दापयति इति रूपं कथं सिद्ध्यति, दा इति धातुः धातोः अन्ते पकारः योजयित्वा अयति योजयित्वा, तत्र अयति इति कथं भवति इति वयं स्मरन्ति वा? चुरादिगणे वयं दृष्टवन्तः, निच् प्रत्ययः तिङ् प्रत्ययः योजयित्वा अयति, तदपि योजयित्वा दापयति इति भवति। निजन्तरूपं दा धातुः दापयति। अतः अत्र कित् इत्युक्ते ककारः अन्ते भवति चेत् तत्र पुक् शुक्, तत्रापि शकारः, शकारस्य आगमः भवति। उकारः केवलम् उच्चारणार्थं, ककारः सूचयति कुत्र शकारस्य आगमः भवति इति। ककारः अस्ति इति कारणेन अन्ते इति वयं ज्ञातुं शक्नुमः। किमपि संशयः अस्ति वा? उदाहरणं शुक् शुक् आगमस्य अस्तु, अहम् उदाहरणं पश्यामि चेत् स्मरणं सुलभः। अनन्तरम् अहं योजयामि। इदानीम् अहम् अष्टाध्यायी मध्ये दर्शयिष्यामि। तत्र भी इति धातुः रुधादिगण धातु, जुहोत्यादि गणधातुः। तत्र तस्य निजन्तरूपाणि धातु, निजन्तधातु तत्र भीषि इति अस्ति। अत्र त्रयः धातु रूपं सन्ति तत्र। भायि, भायि एव वयं पठितवन्तः। बापि तादृशं भीषि इत्यपि अस्ति। तत्र भीषि तत्र शकारस्य आगमः भवति। शुक् इति कारणेन भी धातुः, तदनन्तरं शकारस्य आगमः भवति। तदनन्तरं निच् प्रत्ययः योजयित्वा ई योजयित्वा भीषि इति भवति। अवगच्छति वा? भी इति धातुः तत्र शुक् भवति। शुक् इत्युक्ते शकारस्य आगमः। शुक् का अन्ते अस्ति इति कारणेन अन्ते एव भवति शकारस्य आगमः। अतः धातोः अन्ते भवति भीषि, तत्र भीष् इति भवति। तदनन्तरं निच् प्रत्ययः ई योजयित्वा भीषि इति भवति। परन्तु तत्र लट्लकाररूपं भीषयते इति दत्तं। So she becomes, she is to, the ikarah asti because to indicate that this is a nijanta dhatu. Is that nijanta nijanta roopam, right? Nijanta roopam. Okay.
to indicate, but then the ikarah lopah latlakara rupe, because tatra it says bhishayati, bhishayate. वयं तदनन्तरं तिङ् प्रत्ययः योजयामः किल तत्र इ इति निष्प्रत्ययः इकारस्य गुणः भवति ये इति भवति इकारः निष्प्रत्ययः इकारस्य गुणः भवति अतः इ ये इति भवति तदनन्तरं तिङ् प्रत्ययः योजनीयम् अत्र अस्ति ये योगः सन्धिकार्यम् एचोयवायावः इत्यनेन ऐ आदेशः भवति ये स्थाने अतः अयति अत्र तिङ् प्रत्ययः आत्मनेपदिरूपम् इत्यनेन भीषयते बहूनि सोपानानि सन्ति सो शुक् इत्यस्य उदाहरणं भीषि इति धातुः निजन्तधातुः भी इति धातुः तस्य निजन्तधातुः भीषि अस्तु अनन्तरं योजयामि उदाहरणं शुक् उदाहरणमपि योजयिष्यामि चिन्ता मास्तु महोदय दिस् इस् a lot to remember. Okay. मित् आगमः तत्र मिदचोन्त्यात् परः इत्युक्ते मित् अचः अन्त्यात् परः अतः अन्तिम अच् वर्णात् परः मित् भवति अत्र उदाहरणार्थम् स्वीकुर्मः चेत् अत्र अकारस्य आगमः मकारः अन्ते अस्ति अतः किं सूचयति तत्र मित् आगमः अस्ति इति सूचयति मित् इत्युक्ते अन्तिमस्वरात् अनन्तरम् एव अकारस्य आगमः भवति इत्युक्ते अकारस्य आगमः भवति कुत्र भवति अन्तिमस्वरात् अनन्तरम् उदाहरणार्थम् अनुडुः इति एकः शब्दः अस्ति वृषभः इति अर्थः तत्र भवति अकारस्य आगमः भवति अनुडुः इति शब्दः सम्बुधि प्रत्यये सु इत्युक्ते सम्बोधनरूपस्य प्रत्ययः सु विभक्तिरूपाणि सन्ति किल तत्र सम्बोधनविभक्तिरूपमपि अस्ति अनुडुः इति शब्दस्य सम्बोधनप्रत्ययः सु तत्र पश्यतु अनुडुः तत्र अकारः अस्ति नकारः अस्ति अकारः अस्ति डकारः अस्ति उकारः अस्ति हकारः अस्ति त्रयः स्वराः सन्ति त्रयः स्वराः सन्ति अकारः इति एकः स्वरः अपरः अकारः तदनन्तरम् उकारः किन्तु तत्र अकारस्य आगमः कुत्र भवति अन्तिमस्वरात् अनन्तरमेव भवति अन्तिमस्वरः उकारः एव तस्मात् अनन्तरमेव अकारस्य आगमः भवति अन्त्यात् परः अवयवः मित् अन्त्यात् परः कस्य अन्तात् अन्तिमस्वरात् परः तत्र एव आगमः भवति अकारस्य आगमः भवति अवयवः इत्युक्ते पार्ट् इति अर्थः तत् मित् पार्ट् इस् विच् वन् द लास्ट् लेटर् आफ् द स्वरा आफ्टर् दट् ओन्ली द आगमः मित् विल् कम् मित् इत्युक्ते आगमः इत्युक्ते कस्य आगमः इति अस्ति इति कारणेन अकारस्य आगमः त्रयः स्वराः सन्ति किन्तु अन्तिमस्वरात् परमेव भवति आगमः अतः अनन्तरमेव अकारस्य आगमः भवति तदनन्तरं हकारः अस्ति एव तत्र सन्धिकार्यं भवति अतः उकारः यन् सन्धिकारणेन वकारः आदेशः भवति अतः अनड्वः
इति भवति। तदनन्तरम् अन्यत् सूत्रं भवति, अतः अकारस्य स्थाने नकारः आदेशः भवति, अतः अनडुवन् इति सम्बोधनरूपम्। अनडुः शब्दस्य सम्बोधनरूपम् अनडुवन्। किमपि संशयः अस्ति वा? अनडुः इत्युक्ते वृषभः इति अर्थः। अहम् एतत् उदाहरणं किमर्थं स्वीकृतवती इत्युक्ते अत्र रुदादिगणे सर्वेषु धातुषु एकः एव अच्वर्णः अस्ति। अतः वयं दृष्ट्वा किं चिन्तयामः, अकारस्य आगमः मध्ये भवति इति। तत्र केवलं मध्ये इति न भवति, अन्तिमस्वरात् अनन्तरं भवति। अनडुः शब्दे बहवः अच्वर्णाः सन्ति इति कारणेन स्पष्टं भवति इति कारणेन तत् उदाहरणं स्वीकृतवती। अस्तु, इदानीं रुदादिगणे किं भवति इति पश्यामः। रुदादिगणे अजन्तदातवः नास्ति, केवलम् अलन्तदातवः एव सन्ति। अत्र अनदन्तगणः रुदादिगणः, तत्र मूलरूपं विकरणप्रत्ययः श्नम्। शकारस्य लोपः भवति, मकारस्य लोपः भवति, केवलं विकरणप्रत्ययः नकारः एव अवशिष्यते। तत्र किमर्थं मित् इत्युक्ते, तत्र पश्यतु, विकरणप्रत्यय मूलरूपे श्नम् नम् इति अस्ति। नम् इति अस्ति इति कारणेन तत्र मिदचोन्त्यात् परः मित् इत्यस्य प्रसक्तिः तत्र भवति इति अर्थः। अतः नकारस्य आगमः कुत्र भवति इत्युक्ते अन्तिमस्वरात् अनन्तरं भवति। नुम् आगमः, अत्र नम् अस्ति, रुदादिगणे नम् एव, किन्तु उदाहरणार्थं नुम् इत्यपि अहं स्वीकृतवती। नुम् इत्यपि आगमः भवति, रुदादिगणे न, केवलं नुम् आगमः भवति। अत्र नुम् इत्युक्ते नकारस्य आगमः, उकारः केवलम् उच्चारणार्थं, मकारः अन्ते अस्ति इति कारणेन वयम् अवगन्तुं शक्नुमः तत्र नकारस्य आगमः अन्तिमस्वरात् अनन्तरं भवति इति। ओके, इदानीं वयं रुदादिगणस्य धातुः चिद् स्वीकुर्मः। तत्र चकारः अस्ति, इकारः अस्ति, दकारः अस्ति, केवलम् एकः एव अच्वर्णः इकारः अस्ति। तस्मात् अनन्तरम् एव नकारस्य आगमः भवति। नम् नम् इत्युक्ते तत्र नकारस्य आगमः, अन्ते मकारः अस्ति इति कारणेन वयम् अवगन्तुं शक्नुमः मित् आगमः इति। मित् आगमः इत्युक्ते अन्तिमस्वरात् एव आगमः भवति इति अर्थः। अतः नकारस्य आगमः इकारात् अनन्तरं भवति, अतः एव चिनद्, चिद् चिनद् इति भवति। तदनन्तरं तिङ् प्रत्ययः योजयित्वा तत्र सन्धिकार्यं भवति, करि च इति सन्धिकार्यम्। अतः एव तृतीयवर्णस्य स्थाने प्रथमः वर्णः आदेशः भवति। अतः दकारस्य स्थाने तकारः आगच्छति आदेशः, तदनन्तरं ति योजयित्वा छिनत्ति। अत्र 25 हलन्तदातवः सन्ति। तत्र धात्वाङ्गे गुणः न भवति, केवलं सन्धिकार्यं भवति, भिन्न भिन्न सन्धिकार्यं भवति। रुद् इति धातुः तत्र रुणद्दि, बिद् बिनत्ति, छिद् चिनत्ति। अतः अत्र अन्ते दकारः अस्ति चेत् इत् ति इति भवति अन्ते, बिनत्ति छिनत्ति। युज् बुज्, तत्र जकारः अस्ति अन्ते, अतः सन्धिकार्यमपि भवति तत्रापि। तत्र युनक्ति भुनक्ति इति भवति। पिश् अत्र पिनष्टि इति भवति। एकनिमिषम् अहं
अष्टाध्यायी गत्वा एकवारं दर्शयिष्यामि, स्पष्टं भवति इति चिन्तयामि। युज् आदौ बिद् धातुः स्वीकुर्मः। तत्र बिद् धातुः निजन्तेन कर्तृ भिनत्ति इति भवति। तत्र पश्यतु, आदौ बिद् योगः तिङ् प्रत्ययः, तदनन्तरम् अत्र श्नम् इति विकरणप्रत्ययः नम् इति अस्ति इति कारणेन नकारस्य आगमः अत्र भवति अच् वर्णात् अनन्तरं। करिच इत्यनेन दकारस्य स्थाने तकारः आदेशः भवति। तृतीयवर्णस्य स्थाने प्रथमः वर्णः आदेशः भवति करिच इति सूत्रेण। महोदय, भिनत्ति इट्स् लैक् तकारः द्विवारम् आगच्छति। दकारस्य स्थाने तकारः, अतः एकः इत् अस्ति, तदनन्तरं तिङ् प्रत्ययः ति, सो इत् ति इति अस्ति। तादृशं युज् तत्र युज् जकारस्य तकारः भवति किल? तत्र चोः कुः, अतः एव सो युनज् तत्र अस्ति। जकारस्य स्थाने का वर्गीयवर्णः आदेशः भवति, तृतीयवर्णः जकारः, अतः तृतीयवर्णः आदेशः भवति गकारः। तदनन्तरं करिच किं भगिनि? I said the same thing, Mahodaya. So जकारः तृतीयवर्णः, अतः तृतीयवर्णः कावर्गीय तृतीयवर्णः गकारः आदेशः भवति चोः कुः इत्यनेन। तदनन्तरं करिच इत्यनेन तृतीयवर्णस्य स्थाने प्रथमः वर्णः आदेशः भवति, अतः एव युनक्ति। अत्र सोपानि द्वयं अस्ति, सोपानद्वयं। प्रथमसोपानं चोः कुः, तदनन्तरं करिच। सन्धिकार्यं किञ्चित् भवति रुदादिगणे, गुणकार्यं नास्ति, सन्धिकार्यम् अस्ति। तदनन्तरं पिष् इत्यपि धातुः, पिष् इत्यपि धातुः अस्ति। तत्र पिष् अपि तादृशमेव। पिष् तत्र ष्टुनाष्टुः इत्यनेन टकारः भवति अन्ते। अत्रापि पिष् इति अस्ति आदौ, तदनन्तरं विकरणप्रत्ययः नकारः योजयित्वा पिनश् योगः तिङ् प्रत्ययः ति, ति स्थाने ति ष्टुनाष्टुः इति सन्धि भवति, अतः ति स्थाने ति भवति, अतः एव पिनष्टि। अस्तु, तावदेव रुदादिगणस्य विषये। तत्र मुख्यः विषयः इत्युक्ते विकरणप्रत्ययः नम् श्नम्, मूलविकरणप्रत्ययः श्नम् इति अस्ति, अतः एव नकारस्य आगमः तत्र अन्तिम अच्वर्णात् अनन्तरं भवति इति स्मरन्तु। वयं रुदादिगणे पश्यामः चेत् सर्वत्र मध्ये एव भवति। तद्दृष्ट्वा वयं किं चिन्तयामः, ओ मध्ये नकारः योजनीयमिति। तादृशं न, मध्ये न, तत्र अन्तिम अच्वर्णात् अनन्तरं योजनीयं। रुद् रुणद् इति भवति, बिद् भिनद्, चिद् चिनद्, सर्वत्र मध्ये एव भवति नकारः, किन्तु वस्तुतः मध्ये इति न, अन्तिम अच्वर्णात् अनन्तरम् इति अस्माभिः स्मर्तव्यम्। अनन्तरम् अदादिः। अदादिः सरलः एव। तत्र सप्ततिः धातवः सन्ति। अदादिगणे
शप् प्रत्ययः आसीत् किन्तु तस्य लोपः भवति, अतः विकरणप्रत्यये किमपि नास्ति, किन्तु आदौ शप् आसीत् इति कारणेन तत्र किञ्चित् कार्यं भवति एव, गुणकार्यं भवति। शप् इत्यस्य प्रभावं तत्र अस्ति एव, लोपः even though it disappeared, still its effect is there. कार्यं किं कार्यं भवति इत्युक्ते गुणकार्यं तत्र भवति। अतः धातुः विकरणप्रत्यये किमपि नास्ति, तिङ् प्रत्ययः ति योजनीयम्। अत्र आकारान्तदातवः 15 धातवः सन्ति, तेषु प्रसिद्धः धातवः ये सर्वे, केवलम् अत्र धातुः तदनन्तरं तिङ् प्रत्ययः ति योजनीयं तावदेव। अतः या धातुः याति, स्ना स्नाति, पा पाति, मा माति, वा वाति, भा भाति, क्या क्याति। तदनन्तरम् इकारान्तः ईकारान्तः अस्ति चेत् तत्र गुणकार्यं भवति एव, अतः एव क्षम्यताम्, गुणकार्यं भवति एव। अतः तत्र इ इति धातुः इकारस्य स्थाने एकारः भवति, अतः एति इति भवति। एति इत्युक्ते गच्छति इति अर्थः। तादृशम् ईकारान्तः अस्ति चेदपि तत्र गुणकार्यं भवति, अतः एव शी शे इति भवति। शी शेते इत्युक्ते टु स्लीप् इति अर्थः। तत्र विशिष्टधातुः ई धातुः इति अस्ति। किमर्थं विशिष्टधातुः इत्युक्ते तत्र अधि इति उपसर्गः नित्यं भवति, सर्वदा अधि इति उपसर्गः ई धातोः पूर्वं भवति, अतः एव अधियोगः ई योगः ते अधीते, अधीते इति भवति। अध्ययनम् इति वदामः किल, सो अधीते, अधीते इत्युक्ते टु स्टडी इति अर्थः। अतः ई धातुः तत्र सर्वदा अधि इति उपसर्गः आदौ भवति, केवलम् ई धातुः इति न भवति, तस्मात् पूर्वम् उपसर्गः योजनीयम्, तदनन्तरम् एव रूपाणि सिद्ध्यति, लट्लकाररूपाणि। तत्र उकारान्त उकारान्त धातवः अपि 15 सन्ति। तत्र वृद्धिकार्यं भवति, गुणकार्यं न, वृद्धिकार्यं भवति। अतः ऊकारस्य स्थाने औ इति आदेशः भवति। नु ति, तत्र इन्नु ऊति उकारस्य स्थाने औ आदेशः भवति, वृद्धिः अस्ति इति कारणेन, अतः नौति। स्तु स्तौति, यु यौति, कु कौति इति भवति। ओकारान्त धातुः तत्र किमपि कार्यं न भवति, केवलं धातुद्वयमेव अस्ति उकारान्त धातुः। तत्र सु धातुः किमपि न भवति, किमपि केवलं तत्र तिङ् प्रत्ययः योजनीयं तावदेव, तत्र किमपि गुणकार्यं वृद्धिकार्यं किमपि न भवति, केवलं सु धातुः तदनन्तरं ते तिङ् प्रत्ययः। ब्रू धातुः किञ्चित् भिन्नरूपाणि भवन्ति, अतः ब्रू धातुः इत्युक्ते ब्रवीति इति स्मरन्तु। ब्रू धातुः विशिष्टधातुः, तत्र ब्रू धातुः ब्रवीति इत्युक्ते टु स्पीक् इति अर्थः। ऋकारान्त धातुः केवलम् एकः एव धातुः अस्ति, जागृ, तत्र गुणकार्यं भवति, ऋकारस्य स्थाने अर् आदेशः भवति, अतः जागर्ति इति भवति। अतः स्मरन्तु, तत्र मिश्रणमस्ति, वृद्धिकार्यमपि भवति, गुणकार्यमपि भवति, केषुचित् धातुषु गुणकार्यं भवति, केषुचित् धातुषु किमपि न भवति, एतादृशं सर्वम् अस्ति तत्र। अतः इकारान्तः ईकारान्तः अस्ति चेत् गुणकार्यं भवति, ऋकारान्तः अस्ति चेदपि गुणकार्यं भवति,
उकारान्तः अस्ति चेत् वृद्धिकार्यं भवति। ऊकारान्तधातौ केवलं द्वयमेव अस्ति, तत्र सु इति धातौ किमपि न भवति, ब्रू इति धातौ किञ्चित् कार्यं भवति। तत्र ब्रू धातु अहं दर्शयामि। तत्र ब्रू इति मुख्य प्रसिद्धः धातुः अपि, अतः वयं पश्यामः। ब्रू धातु ब्रवीति। अत्र पश्यतु, अत्र विशिष्टकार्यम् एकं कार्यं भवति। अत्र ईट् इति आगमः अस्ति, ई इत्यस्य आगमः अस्ति। इकारस्य न, इडागमः न, ईकारः, ईकारस्य आगमः भवति। तत्र सूत्रमस्ति, तस्य सूत्रेण तत्र ब्रू धातौ मध्ये विकरणप्रत्ययः न, तत्र ईकारस्य आगमः भवति। अतः ब्रू ईति इति भवति। तदनन्तरं ब्रू ऊकारस्य गुणकार्यं भवति, अतः एव ओ इति भवति, ब्रू ब्रो इति भवति। तदनन्तरम् एचोयवायावः इत्यनेन ओ स्थाने औ आदेशः भवति, अतः ब्रवीति इति अस्ति। अत्र नूतनविषयम् इत्युक्ते ईकारस्य आगमः मध्ये भवति। ईकारः अत्र अस्ति इति कारणेन एव अत्र गुणकार्यं भवति, ब्रू ब्रो इति भवति। तदनन्तरं पुनः अत्र ओ अनन्तरम् ईकारः अस्ति इति कारणेन एचोयवायावः सन्धिकार्यं भवति, अतः एव ओ स्थाने औ आदेशः भवति। अतः ब्रवीति इति अन्तिमरूपम्। सो नूतनविषयः इत्युक्ते तत्र केवलं ईकारस्य आगमः, तस्य कारणेन गुणकार्यमपि भवति। तदनन्तरं एचोयवायावः अपि भवति। अदादिगणे अन्ये अजन्तदातवः नास्ति एव। अदादिगणे अजन्तदातवः, अन्ये अजन्तदातवः इत्युक्ते ऋकारान्तदातवः नास्ति, एकारान्तः, ऐकारान्तः, ओकारान्तः, औकारान्तः किमपि नास्ति। केवलं ऊकारान्तः अपि केवलं धातुद्वयमेव अस्ति। ऋकारान्तदातवः एकः धातुः एव। अस्तु, इदानीं हलन्तधातुः विषये पश्यामः। तत्र हलन्तधातौ सरलः एव, किमपि विशिष्टकार्यम् इति नास्ति। केवलम् अत्र धातुः तदनन्तरं तिङ् प्रत्ययः ति योजनीयम्। अतः अस् योगः ति अस्ति, अद् योगः ति अस्ति। अत्र सन्धिकार्यं भवति। दकारस्य स्थाने तकारः आदेशः भवति करीच इत्यनेन, अतः अद् ति अस्ति इति भवति। वचिति वक्ति, तत्र कुणाष्टुः, क्षम्यतां, जुहोत्यादिः इति वयं पश्यामः किं भवति। न जुहोत्यादि न, अदादिः एव। आं, क्षम्यतां, क्षम्यतां भगिनि, अदादिः एव तत्र भवति, जुहोत्यादिः इति न। धन्यवादः भगिनि। अतः अदादिः हलन्तदातवः, तत्र केवलं ति योजनीयं तावदेव। तत्र सन्धिकार्यं भवति एव। तत्र दकारः अस्ति चेत् तस्मिन् स्थाने प्रथमवर्णः करीच इत्यनेन भवति, अतः अस्ति। तादृशं चोः कुणाष्टुः इत्यनेन च वर्गस्य स्थाने क वर्गः आदेशः भवति, अतः प्रथमवर्णः च, तस्य आदेशः प्रथमः वर्णः ककारः भवति, अतः वक्ति इति भवति। च स्थाने क अस्ति, किमपि नास्ति, तत् अस्ति पुनः आगच्छति। अस्तु, तदनन्तरं चकास्ति, चकास् इति धातुः, तत्र केवलं ति योजनीयं तावदेव।
तत्रापि तावदेव शास् योगः ति शास्ति। किन्तु इकारान्तदातौ उकारान्तदातौ गुणकार्यं भवति, अतः द्विष् द्वेष् इति भवति। तत्रापि ष्टुनाष्टुः इत्यनेन सन्धिकार्यं भवति, अतः द्वेष्टि इति भवति। तत्रापि वि स्थाने वे गुणकार्यं भवति, इ स्थाने ये इत्यनेन वि वे। तदनन्तरं करि च इत्यनेन तृतीयवर्णस्य स्थाने प्रथमः वर्णः आदेशः, अतः वेति। यथा अदिति अत्ति तादृशं विदिति वेति सन्धिकार्यं। रुद् धातुः तत्र रोद् रु रो इति भवति गुणकार्यम्, उ स्थाने ओ। तत्रापि एकं विशिष्टकार्यं भवति, किम् इत्युक्ते इकारस्य आगमः भवति। ब्रू धातौ वयम् ईकारस्य आगमः दृष्टवन्तः, तत्र रुद् धातौ इकारस्य आगमः भवति, ईकारस्य न, इकारस्य। अतः एव रोदिति, रुद् रोदिति भवति। तदनन्तरम् इकारस्य आगमः भवति इति कारणेन रोदि रोदिति। ब्रू धातौ ईकारस्य आगमः, रुद् धातौ इकारस्य आगमः। तत्र केवलं गुणकार्यं भवति, रुद् रोदिति। तदनन्तरम् इकारस्य आगमः भवति, अतः रोदि। तदनन्तरं तिङ् प्रत्ययति रोदिति इति भवति। तदनन्तरं स्वप् इति धातुः, तत्रापि किमपि तत्रापि यथा रुद् धातौ इकारस्य आगमः भवति, तत्रापि इकारस्य आगमः भवति स्वप् धातौ अपि, अतः एव स्वपिति। स्वप् इकारः ति स्वपिति। यथा रुद् धातौ इकारस्य आगमः तथा स्वप् धातौ अपि इकारस्य आगमः। अत्र विशेषधातवः इत्युक्ते लिह् धातुः, तत्र हकारस्य स्थाने टकारः आदेशः भवति, गुणकार्यं भवति, अतः एव लि ले इति भवति। दुः अपि तादृशमेव विशिष्टकार्यं, तत्र केचनानि कार्याणि भवन्ति, अतः दुः दोग्धि इति भवति। दु दो इति गुणकार्यं, हकारस्य स्थाने तत्र किञ्चित् अन्यत् किमपि कार्यं भवति, अतः दोग्धि इति अन्तिमरूपं भवति। अतः अदादिगणे गुणकार्यम् इकारान्ते उकारान्ते भवति। तदनन्तरं केषुचित् धातुषु इकारस्य आगमः भवति, केवलं ब्रू धातौ ईकारस्य आगमः भवति। तदनन्तरं विशेषधातवः लिह् दुः अपि अस्ति तत्र। किमपि संशयः अस्ति वा? So the ikarasya agamah tatra idagamah nasti. न Okay. तत्र न किमपि कथं जानीमः इडागमः नास्ति इति? कथं जानीमः? सूत्रं दृष्ट्वा एव ज्ञातुं शक्यते? सूत्रं दृष्ट्वा एव। ओके। तत्र इडागमः एव भवति, किन्तु तत्र सूत्रं दृष्ट्वा एव वयं ज्ञातुं शक्नुमः। तत्र किमपि अत्र पश्यतु कमेण्ट् मध्ये, तत्र
atra sarvadhatuka affix beginning with a consonant other than ya gets the augment it after the root rud tatra किमपि अन्यत् कार्यं भवति किन्तु तत्र सूत्रं दृष्ट्वा एव वयं ज्ञातुं शक्नुमः किन्तु रुद् धातुः इति विशिष्टधातुः अतः अत्र रोद् इति तत्र इकारस्य आगमः भवति इति स्मरन्तु यथा भ्रू धातौ ईकारस्य आगमः तादृशं रुद् धातौ इकारस्य आगमः इति स्मरन्तु उत्तरस्य बलादे सो अदादिगणे किञ्चित् अधिकः विषयः एव सन्ति अधिकाः विषयाः विकरणप्रत्ययः नास्ति किन्तु तत्र बहवः धातवः बहवः नियमाः एतादृशम् अस्ति एव किन्तु स्मरन्तु गुणकार्यं भवति अदादिगणे गुणकार्यं भवति शप् इति विकरणप्रत्ययस्य लोपः भवति तथापि तस्य प्रभावं तत्र अस्ति एव प्रभावम् इत्युक्ते तत्र एफेक्ट् किम् अस्ति इत्युक्ते कार्यं गुणकार्यं भवति अदादिगणे अतः भ्वादिगणे चुरादिगणे तनादिगणे अदादिगणे गुणकार्यं भवति सो महोदय भवती सर्वं स्मरति वा सर्वं नास्ति भगिनि अहमपि पुनः पुनः दृष्ट्वा एव किन्तु केचन विशिष्टधातवः सन्ति चेत् अहं स्मर्तुं शक्नोमि See, I always follow one thing atra I will try to know the exceptions because atra 90% will be of the same type only 10% will have exception but that exception will only create confusion so instead of practicing that 90% of the dhatu again and again we have to focus on the exception part so that if you know the exception you'll get more clarity on the regular thing so I try to remember the exceptions as much as possible अहं स्मरामि रूपं स्मरामि परन्तु नियमाः कठिनः आगच्छति भगिनी आगच्छति चिन्ता मास्तु आगच्छति instinctively the rupas are easier to remember I mean not instinctively but maybe anyway well prayatnam karomi so prasiddhah dhatavah ye sarve adadiगणे अद् हन् विद् अस् शि अधि योगः इ षड् धातवः प्रसिद्धधातवः अदादिगणस्य धातवः to see which dhatu which ganah ईक्ष धातुः वा ऐक्ष्यते see there vriddhi bhavati I think that is in the lang lakara okay so ikshate which ganah iksha I think it's only ikshate tudadi ganah iti chintayami ikshate okay so vikarana pratyayah a iti bhavati रूपं ईक्षते इति भवति किल अत्र अकारः भवति एकनिमिषम् अकारः मध्ये अस्ति अतः ईक्षते इति भवति इति चिन्तयामि ओके ईक्ष् धातुः स्वादिगणस्य धातुः स्वादिगणे ईक्षते ओके सो हलन्त धातुः तत्र
उपधावर्णः इति किमपि न भवति इत्युक्ते स्वरः उपधावर्णः तत्र नास्ति तदनन्तरम् इक् इष् अस्ति अत्र उपधावर्णः हलन्तवर्णः एव अस्ति उपधावर्णः स्वरः नास्ति सो ईश् धातुः अपि बादिगणस्य धातुः एव From the Bhagavata shloka, Vasudeva aikshata iti bhavati. Krishnasya janana samaye. Okay. Astu. Aikshata. Bhavati smaranti eva samyak. No. Astu. जुहोत्यादि वयम् अग्रिमवर्गे एव पश्यामः तत्र बहवः विषयाः सन्ति अतः जुहोत्यादि अहं चिन्तितवती अद्य एव अहं पाठयामि इति किन्तु अग्रिमवर्गे एव वयं पठिष्यामः तस्मिन् विषये सरलः एव चिन्ता मास्तु सरलः एव जुहोत्यादि अपि महोदय पुनरावर्तनम् अद्य कक्षस्य पुनरावर्तनम् अपि करणीयम् इति अग्रिमवर्गे वयम् अभ्यासं किञ्चित् कुर्मः अभ्यासं कृत्वा स्पष्टं भवति अभ्यासं कृत्वा तदनन्तरं जुहोत्यादिगणस्य विषये अपि पठिष्यामः कालः अस्ति चेत् अभ्यासं कृत्वा कालः अस्ति चेत् जुहोत्यादि बहवः विषयाः नियमाः स्मरणीयम् अहं पूर्वं चिन्तितवती अद्य जुहोत्यादि अहं पाठयामि इति अतः अग्रिमवर्गे सर्वेषु गणेषु धातवः स्वीकृत्य तस्य अभ्यासं कुर्मः इति तेषाम् अभ्यासः कुर्मः इति चिन्ता मास्तु अग्रिमवर्गे वयम् एकवारं पुनरावर्तनं कृत्वा अभ्यासं कृत्वा तदनन्तरं जुहोत्यादिगणस्य विषये अपि पठिष्यामः धन्यवादः महोदय अस्तु प्रार्थनाश्लोकम् उक्त्वा स्थगयामः वदति वा प्रार्थनाश्लोकम् अहं करोमि अहं ओके सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादः महोदय धन्यवादः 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 महोदय धन्यवादः महोदय